जातम्। ओम नारायणः परो व्यक्तादन्तमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तदीपा च मेदिनी। द्वादशमे अध्याये संहितायां द्वादशाध्यायः। कालस्य तस्य शास्त्रस्य मन्दप्रचारता कथमभूत् इति वीप्सायां त्रेतादो रजः तमः इति गुणानां वैषम्यात् शास्त्रस्य मन्दप्रचारः आसीत्। तत्र वाच्यायनेन वेदविभाजनं वाच्यायनं मन्ये वाच्यायनेन तत्र ततक्ष भगवान् पूर्वम् अपान्तरतमा मुनिः ये जातमस्य अध्ययनं जातं कपिलेन सांख्य विभाग ये त्रयी सांख्यम योगः पशुपतिमतं वैष्णवमतम् इति क्रमेण आदौ कापिलेयं सांख्य तदनन्तरं हिरण्यगर्भ योगशास्त्रं पातंजल योगशास्त्रात् पूर्ववर्ती कश्चित् योगशास्त्रम् आसीत् हिरण्यगर्भशास्त्रं यत् तस्य केशी सूक्तादौ तस्य वर्णनं वर्तते योगिनां योगस्य ज्ञानं प्रथमं मनस्तत्त्वाय सुविधा धिया इत्यादिवत् तेषां वर्णनं वर्तते। ऋग्वेदे वर्तते इति ऋग्वेदे वर्तते। शिवेन पाशुपतविभाजनं शिवेन तदनन्तरं पाशुपतमतं पाशुपतयोगसूत्राणि सन्ति पंचव्याख्यात्मकं कौण्डिन्यमुनिना तस्य व्याख्या प्रणीता तस्यापि पाशुपतास्त्रं तत् पशुपाशविमोचनमेव तत्र मुख्यं। पाशुपतास्त्रे पाशबद्धो भवेत् जीवः पाशुमुक्तः सदाशिवः पाशानां विमोचनं तत्र अभिप्रेतं। तदनन्तरं भगवता पाञ्चरात्र विभजनं सदागममयात् तस्मात् केवलात् दिव्यशासनात् निर्ममे शास्त्रमुद्धृत्य स्वयं विष्णुरसंकुलम्। ततः तत्परव्यूह विभव स्वभावादि निरूपणं पाञ्चरात्रावयं तंत्रं मोक्षैक फललक्षणम्। अन्येषां तु अवान्तरफलम् अपि तावत् भवति किन्तु पाञ्चरात्र आगमस्य केवलं मोक्षफलम् एव तावत् भवति। मोक्ष सुदर्शनावयो मोक्षः नाम वैकुण्ठप्राप्तिः वैकुण्ठगमनम् एव मोक्षः भवति वैष्णवानां। सुदर्शनावयो योऽसौ संकल्पो वैष्णवः परः स्वयं विविधेतेन पंचधा पंचवक्त्रगः। अत्र पंचवक्त्रगः पंचवक्त्रशः पंचरात्र आगमस्य पंचविधत्वं पंचमुखसम्बन्धात् भवति। अत्र पंचमुख मन्ये कश्चित् भगवतः विष्णोरपि पंचमुखात्मकं रूपं वर्तते। सस्वयं यतो हि सस्वयं विविधे अत्र भगवान् अहिर्बुधन्यः विष्णुम् उद्दिश्य नारायणाख्यस्य परब्रह्मणः संकल्प रूपम सुदर्शनम उद्दिश्य एवं प्रतिपादयति। अध्यायार्थ निगमनम विष्णु संकल्प रूपोयं प्रमाण व्यूह ईरितः शस्त्र शास्त्र विभेदेन किं भूय श्रोतुमिच्छति। अध्यायार्थ अध्याये अध्याय संक्षेपः शस्त्रव्यूह शास्त्रव्यूह विविधं व्यूहं उक्त्वा प्रमाणं नाम शस्त्रमपि प्रमाणं शास्त्रमपि प्रमाणम् उभयविधं प्रमाणम् उक्त्वा इदानीं नारदं पृच्छति भगवान् अहिर्बुधन्यः अग्रे त्वं किं श्रोतुमिच्छति। नारद उवाच सुरासुरगणाराध्यं नमस्ते पार्वती प्रिय त्वत्प्रसादां पठ्यताम् अग्रे उपस्थिताम्। त्वत्प्रसादाच्छुतदेव दिव्यं तद्वैष्णवं यशः यत्तदाद्यं महच्छास्त्रं
न सुदर्शनमयं हरेः तस्मात् पृथक् पृथक् शास्त्रमाहुर्वाच्यायनादयः त्रयी सांख्यं तथा योगशास्त्रं पाशुपतं तथा सात्वतं चेति तद्रूपं शोधमिच्छाम्यहं प्रभो तत्प्रतिवचन प्रतिज्ञा अहिर्बुद्धिन्यः शृणु नारद तत्त्वेन तेषां रूपं पृथक् पृथक् संकल्पो यावता विष्णोर्भेदेन व्यवतिष्ठते तत्र त्रयीमयं रूपम् आद्यं सर्वार्थदर्शनं ऋक्यजुस्सामरूपत्वात् त्रयी सा परिकीर्तिता कार्यभेदात् त्रयीत्वेऽपि चतुर्धा सा प्रकीर्तिता ऋचो यजोंषि सामानि यतर्वाङ्गिरसस् वाङ्गिरसस्तथा चातुर्होत्र प्रधानत्वात् दृगादित्रतयं त्रयी त्रितयं त्रयी अत्र केषाञ्चित् वेदत्रयी वा वेदचतुष्टयं वा इति केषाञ्चित् भ्रमः भवति तद् निराक्रियते कार्यभेदात् त्रयीत्वेऽपि कार्यभेदात् त्रयीत्वेऽपि वेदत्रयी इति प्रसिद्धं चतुर्धा सा प्रकीर्तिता सा श्रुतिः त्रयी चतुर्धा प्रकीर्तिता ऋचो यजुंषि सामानि यथर्वाङ्गी रसस्तथा चातुर्होत्र प्रधानत्वात् तत्र चातुर्होत्रं चतुर्विधं भवति कति सन्ति वीतिहोत्रम् आविर्होत्रं तत् चतुर्विधं होत्र प्रधानत्वात् ऋगादि त्रितयं त्रयी चातुर्होत्र कश्चित् कर्म चतुर्विधं यत् हवन होमः भवति तेषां प्राधान्येन अथर्ववेदः और ऋगादि त्रितयं त्रयी ऋगादि त्रितय विपेक्षया त्रयी त्रयी सांख्यं योगः इत्यादिवत् तत्र त्रयी एव वेदत्रयी एव तावत् अभिप्रेतं चातुर्होत्र प्रधानत्वात् चतुर्वेदः अर्थात् ऋग्यजुस्साम अथर्वः इति चतुर्णां ग्रहणं भवति अथर्वाणां पृथक्करणे हेतुः अथर्ववेदः पुरा एक एव आसीत् यत् पुरा एक एव वेदः आसीत् इति प्रोक्तं नियताध्यायी तत् किमासीत् लक्षमन्त्रसङ्ख्या तस्य कश्चित् नाम आसीत् पूर्वं नियुताध्यायिकं पूर्वं हाँ तत् एक एव वेदः आसीत् भगवते वर्तते प्रणवः वेद एव आसीत् ऋगः एक वेदः एक एव आसीत् एकोऽग्निर्वर्ण एव च इति आदौ नाम कृतादौ तदनन्तरं तस्य वेदत्रयी तस्मात् समुत्पन्न तदनन्तरं अथर्ववेदः वेदत्रयी इत्यस्मात् अथर्ववेदस्य पृथक्करणं जातं पृथक्करणं कथम् अथर्वाङ्गिरसां रूपं सर्व ऋग्यजुषात्मकं तथापि शान्त्याभिचार प्राधान्यात् ते पृथक् कृताः अभिचार प्राधान्यात् शान्ति प्राधान्यात् ऋग्यजुस्साम अभिचार प्राधान्यात् अथर्व चाणक्यमपि कथयति न पुरोहितस्य नियुक्ति अपि अथर्ववेदस्य यः निष्णातः स एव राजां पुरोहितो भवति राज्ञां पुरोहितो राज्ञां तत्र सर्व अविचारः निग्रहः इत्यादि वार्तासु राजैः प्रवर्तितव्यम् शत्रूणां निग्रहार्थम् आचार्यः भवति अथर्वणः अथर्वाङ्गिरसां रूपं सर्वऋग्यजुषात्मकम् अथर्ववेदे सर्वेषां ऋग्यजुसामानां सर्वं ऋग्यजुषात्मकम् अथर्वणाम् अथर्वाङ्गिरसां रूपं सर्वं ऋग्यजुषात्मकं ऋग्वेदस्य ऋचाः अपि सन्ति यजुर्वेदस्य मन्त्राः कण्डिकाः अपि सन्ति सामवेदः पृथक् न कृतं यतोहि ऋचद्यूढः सामगीयते इति शास्त्रे लिखितं ऋग् इति उक्त्या सामवेदस्य विग्रहणम् अञ्जसैव भवत्येव अतएव अथर्वाङ्गिरसां रूपं ऋग्यजुस्सामात्मकं
तथापि शान्त्याभिचार प्राधान्यात् यद्यपि तत्र भेदः नास्ति वेदत्रयी वेदचतुष्टयी इति संख्यायाः तत्र भेदः नास्ति तथापि शान्त्यभिचारादि प्राधान्यात् ते पृथक् कृताः। एकविंशति शाखावान् ऋग्वेदः परिगीयते शतं चैका च शाखा च यजुषाम् एकवर्तमानाम् साम्नां शाखा सहस्रं स्युः पंचशाखा यथर्वणाम् अथर्वणां केवलं पंचशाखा एव भवन्ति अत्र ऋगादि शाखानां विभागः। एकविंशतिः ऋग्वेदस्य एकशतशाखाः यजुषाम् साम्नां सहस्रशाखा और अथर्वणां पंचशाखा इयन्त एव प्रत्यक्षा आम्नायन्ते महर्षिभिः स्मर्यन्ते मुनिभिर्नित्यं लब्धानुज्ञैर्महेश्वरात्। तो महर्षिभिः इयन्ते एतैः शाखानाम् इयन् मात्रमेव निर्णयः वर्तते। मुनिभिर्नित्यं लब्धानुज्ञैर्महेश्वरस्य आज्ञया ये महर्षयः अनुज्ञाताः ये महर्षयः महेश्वरेण अनुज्ञाता तेभ्यः एवं अस्य नियतं शाखादीनां संख्या एवं विधाः निर्णीता। स्मर्यन्ते येषां नैयमिका धर्मा स्वरूपाम्नाय गोचराः। एभ्यः और नैयमिका धर्मा येषां एभ्यः येषु यद्धर्मः निरूपितं तत् धर्मस्य स्वरूपम् आम्नाय गोचरः आम्नायेभ्यः ऋगादिभ्यः एव अधिगम्यते इति अस्य तात्पर्यम्। कल्पो व्याकरणं शिक्षा पठ्यताम्। कल्पो व्याकरणं शिक्षा निरुक्तं ज्योतिषां गतिः छन्दसां विचेश्चेति षडङ्गानि विदुर्बुधाः। स्पष्टम्। मीमांसा न्यायश्चोपाङ्गम् उपाङ्गद्वितीयं चैतन् मीमांसा न्यायविस्तरः धर्मज्ञसमयोऽर्थाश्च वेदवादोत्थितास्तथा निबद्धा च संस्काराचारसन्ततिः धर्मशास्त्रं महर्षीणाम् अन्तःकरणसंभृतम्। एतावता अत्र किञ्चित् भेदः वर्तते। सामान्य अन्यथा तु शास्त्रतः उपांगानि भवन्ति। ऋग्वेदस्य आयुर्वेदः, यजुर्वेदस्य धनुर्वेदः, सामवेदस्य गन्धर्ववेदः, अथर्ववेदस्य स्थापत्यवेदः। किन्तु अत्र अस्मिन् पाञ्चरात्रागमे अरिबुद्धसंहितायां मीमांसा न्याय इत्यादीनाम् एव उपाङ्गत्वेन मीमांसा न्याय विस्तरः उपाङ्गद्वितीयं चैतन् मीमांसा न्याय विस्तरः। मीमांसायाः न्यायशास्त्रस्य उपाङ्गत्वं धर्मज्ञ समयोऽर्थाश्च वेदवादोत्थितास्तथा। अत्र वेदे यत् किञ्चित् कश्चित् वेदस्य यथार्थ तात्पर्य निश्चयार्थम् एते अनयोः इति शास्त्राणाम् उपाङ्गयोः अत्र उल्लेखः वर्तते। निबद्धा च संस्काराचार संसति। तत्र निबद्धा अनिबद्धा एक निबद्धानां ये शास्त्रे लिखितं वर्णनं यस्य वर्तते, अनिबद्धाः ये लोकरूढ्याः शिष्टपरम्परातः यथा गच्छति, आचार संस्काराणाम् आचाराणां च यत् संततिः विस्तरः तद् धर्मशास्त्रं महर्षीणाम् अन्तःकरणसंभृतं अन्तःकरणे स्थितं संभृतं तत् धर्मशास्त्रं भवति। एवम् उपाङ्गद्वितीयं चेतत् इत्यादि कश्चित् अत्र भेदः वर्तते। अतएव किञ्चित् विशेषतया यदि ऐर्वण्यसंहितायाः परीक्षायां पृच्छेत् चेत् उपाङ्गानि उच्यताम्। उपाङ्ग इति स्तरे तत्र आयुर्वेद धनुर्वेद एतेषाम् उल्लेखः न करणीयः। मीमांसा विस्तर इत्येव लेखः उपवेदादि।
अनिर्बुद्धि संहितारीत्या किंचित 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 उपांगः, ये उपांगः उपवेदः नहीं किंतु उपांगः, अङ्गः अङ्गः वेदः वेदांगः उपांगः च अस्य अत्रैव विभ्रमः जातः। विकल्पः व्याकरणं शिक्षा निरुक्तं ज्योतिषं ज्योतिषाङ्गानाम् उपांगानि सन्ति। दर्शनानि न दर्शनानि न मीमांसा न्यायः उपांगत्वेन अत्र स्वीकृतम्। उपांग उपांग उपवेदः नहीं, ये वास्तुवेद धनुर्वेदस्तु उपवेदः वेदाः सन्ति। इतिहास पुराणाख्य उपवेदः प्रकीर्तितः। तत्र उपांगानां कल्पना तत्र नास्ति। 18 विद्यास्थानेषु उपांगानि अंगानि वेदांग षड् वेदांगाः एव सन्ति। और शिक्षा व्याकरण कल्प छंद पुराण न्याय मीमांसा धर्मशास्त्रांग मिश्रिताः मीमांसा न्याय इत्यनयोः शास्त्रेषु षट् शास्त्रेषु अंतर्भावः वर्तते इत्येव अत्र वैशिष्ट्यम्। उपवेदादिकम् उपवेदः इतिहास पुराणाख्य उपवेद प्रकीर्तितः। वास्तुवेदो धनुर्वेदो गान्धर्वश्च तथा मुने आयुर्वेदश्च पंचैत उपवेद प्रकीर्तिताः। पंच इति पंचमः वास्तु गान्धर्व दंडनीति पंचैत इतिहास पुराणाख्य उपवेद प्रकीर्तिता। इतिहास पुराणाभ्याम उपवेदे अंतर्भाव इत्यादि अत्र ऐहिर्बुद्धि संहितायां वैशिष्ट्यम्। अन्यत्र पुराण इतिहासानां पृथक् गणना धर्मशास्त्रे अंतर्भावः। आयुर्वेदश्च पंचैते आयुर्वेदः प्रसिद्धः वास्तु धनुर्गान्धर्व आयुर्वेदः, किन्तु इतिहास पुराणम् आहत्य पंच उपवेदाः सन्ति, अन्यथा तु चत्वारः एव। दण्डनीतिश्च वार्ता च विद्याद्वयमिदं परम्। एकविंशति भेदो यस्य प्रकार प्रकीर्तितः। वाच्यायनादृशे पूर्वं विष्णोर्वाणी समुद्भवात् त्रयीरूपेण संकल्प यद्भेदो विजृम्भितः। स्पष्टम्। अस्य सप्रकारः दण्डनीति वार्ता ये विद्याद्वयम् उपवेदः इतिहास पुराण उपांगानि आहत्य 21 भेदाः सन्ति। अत्र वेदानां 14 विद्यास्थानानि 18 विद्यास्थानानि सन्ति। अस्मदादीनां ये आगमम् आहत्य 18 विद्यास्थानानि यैः उच्यते। आगम अस्मिन् आगमे ऐहिर्बुद्धि संहितायां 21 विद्यास्थानानि गणितानि सन्ति। अत्र हिंदी टीकायां त्रयी वेदांगस्य वेदांग षट् उपांग द्वि संस्कार एवं आचार 2 धर्मशास्त्र 1 उपवेद 5 विद्याएं 2 21 ऐसा एवं 21 दो ही पंच उपवेदाः सन्ति और न्याय मीमांसा उपांगानि सन्ति। तो अष्टकति त्रीणि अधिकानि भवन्ति। 18 विद्यास्थानेषु त्रीणि अधिकानि कल्पयित्वा 11 विद्यास्थानानि सन्ति। त्रयीरूपेण संकल्प यद् भेदो विजृम्भितः। सांख्यस्वरूपम्। सांख्यरूपेण संकल्पो वैष्णवकल्पदात् कपिलादृशेः उदितो यादृशः पूर्वं तादृशं शृणु मेऽखिलम्। षष्टिभेदं स्मृतं तन्त्रं सांख्यं नाम महामुने प्राकृतं वैकृतं चेति मंडले द्वे समासतः। षष्टितन्त्रम् यदिदानीं शास्त्रं मिलति तदेवम् अस्य केचित्सु एवं प्रथा वर्तते यत् भगवान् कपिलः असुरये वोढु इत्यादि आसुरी पंचशिखाय असुराय वा संपूर्णं सांख्यशास्त्रं संक्षिप्य शिक्षितवान्। कृतादौ यत् सांख्यशास्त्रम् आसीत् कापलेयं सांख्यशास्त्रं तदिदानीं न मिलति। अस्य अत्र वर्णनम् अस्ति। सांख्यरूपेण संकल्पो वैष्णवः कपिलादृशेः सांख्यरूपेण
वैष्णवः संकल्पः अत्र यत्र क्वापि वैष्णवः संकल्पः इति उल्लिखितं तत्र सुदर्शनम् इति ऊहनीयम्। उदितो तादृशः पूर्वं तादृशं शृणु मेखिलम्। यादृशं पुरा यत् प्रोक्तं कृतयुगादौ षष्टिविधं स्मृतं तन्त्रं सांख्यं नाम महामुने। यत् षष्टिप्रकारः यत् तन्त्रं वर्तते तस्य सांख्यं तन्त्रम् इति नाम भवति। तस्य द्वे मण्डले प्राकृतं वैकृतं च स्तः तयोः मण्डलं तयोः अग्रे वर्णनं वर्तते। प्राकृतं पृष्ठतः प्राकृतं मण्डलं तत्र द्वात्रिंशद्भेदमिष्यते। तत्र अद्यं ब्रह्मतन्त्रं तु द्वितीयं पुरुषाङ्कितं। त्रीणि तन्त्राण्यथा न्यानि शक्तेर्नियतिकालयोः गुणतन्त्राण्यथ त्रीणि तन्त्रमक्षरपूर्वकं प्राणतन्त्रमथान्यत्तु कर्तृतन्त्रमथेतरत् सामितन्त्रमथान्यत्तु ज्ञानतन्त्राणि पञ्च च क्रियातन्त्राणि पञ्चाथ मात्रातन्त्राणि पञ्च च भूततन्त्राणि पञ्चेति त्रिंशद्वे च विधा इमाः। प्राकृतं मण्डलं प्रोक्तं वैकृतं मण्डलं शृणु। द्वादशं वैकृतम् अष्टाविंशति वैकृतं मण्डलम् और द्वात्रिंशत् प्राकृतं मण्डलम् आहत्य भवति षष्टिभेदं। वैकृतम् अष्टाविंशतिभेदं तन् अष्टाविंशतिभेदं तं मण्डलं वैकृतं स्मृतं। कृत्यकाण्डानि पञ्चादो भोगकाण्डं तथा परं वृत्तकाण्डं तथैकं तु क्लेशकाण्डानि पञ्च च त्रीणि प्रमाणकाण्डानि ख्यातिकाण्डमतः परं धर्मकाण्डमथैकं च काण्डं वैराग्यपूर्वकम् अथैश्वर्यस्य काण्डं च गुणकाण्डमतः परं लिङ्गकाण्डमथैकं च दृष्टिकाण्डमतः परम् आनुश्रविककाण्डं च दुःखकाण्डमतः परं सिद्धिकाण्डमथैकं च काण्डं काषायवाचकं तथा समयकाण्डं च मोक्षकाण्डमतः परम् अष्टाविंशतिभेदं तद्विद्धं विकृतिमण्डलं षष्टितन्त्राण्यथैकैकमेषां नानाविधं मुने। षष्टितन्त्रमिदं साङ्ख्यं सुदर्शनमयं हरेः आविर्बभूव सर्वज्ञाते परमर्षेर्महामुने। सर्वज्ञात महामुनिः कपिलः। ये स्पष्टम् अष्टाविंशतिकाण्डानां इदानीं सांख्यं उक्त्वा योगशास्त्रस्य स्वरूपणं योगशास्त्रस्य स्वरूपं मया संगृहीत भारत सौभाग्य भागवत सारे षष्टि तंत्र प्रसिद्धम् इति मया तत्र कृतं सांख्यशास्त्र कपिलस्य चतुष्षष्टि इति वाक्यस्य का गतिः? षष्टि नहीं चतुष्षष्ट्या तन्त्रैः प्रसवपरतन्त्रैः पशुपतिः चतुष्षष्ट्या पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैक घटना स्वतंत्रं ते तंत्रं क्षितितलम् अवातीतरदिदम्। कापिलेय सांख्य शास्त्रे केवलं कति चत्वारि अध्यायाः सन्ति। तन्त्राख्यः षडध्यायाः सन्ति। तेषु तत्र षट्सु अध्यायेषु तत्र ये पाञ्चरात्रागमे यत् प्रोक्तं तस्य तद्विषये उच्यते यत् पुरा ये लुप्तम् आसीत्, लुप्तं जातं तदा आसुरी मुनये कपिलः भगवान् आसुरेः पुरतः प्रकटयाञ्चकार तं च ये संक्षिप्तं यत् इदानीं सांख्यसूत्रम् इति नाम्ना यत् प्रसिद्धं तत् उपनिबद्धवान्। प्राचीनं यत् सांख्यशास्त्रं षष्ट्यध्यायात्मकं तत् इदानीं लुप्तप्रायः, तस्य केवलं वर्णनमेव इदानीं योगशास्त्रे
विष्णुसङ्कल्परूपं महद्योगानुशासनं योगसंहिताद्वयं हिरण्यगर्भात् उद्भूतं तस्य भेदात् यहापि पांचरात्र अहिर्वज्ञ रीत्या योगानुशासनं विष्णुसङ्कल्परूपं सुदर्शनात् एव अर्थात् हिरण्यगर्भात् उद्भूतं ब्रह्मणः निर्मितम् अत्र पतञ्जलेः उल्लेखः नास्ति। आदौ हिरण्यगर्भेण द्वे प्रोक्ते योगसंहिते एका निरोधयोगाख्या कर्मयोगाह्वया परा। योगः हिरण्यगर्भयोगे द्वे प्रोक्ते योगसंहिते द्वे प्रकारा योगसंहिता वर्तते। निरोधयोगः नाम ज्ञानयोगः, कर्मयोगः नाम कर्मयोगः। गीतासु यत् योग सांख्ययोगः कर्मयोगः ज्ञानयोगः तो द्विविधाः द्वे योग संहिते प्रोक्ते। कर्मयोग निरोधयोगः यच्चित्तवृत्ति निरोधाख्य योगः, कर्मयोगः प्रसिद्धं। कर्मयोगः यत् गीतासु फलाभिसन्धिरहितम् ईश्वरार्पणबुद्ध्या यत् क्रियते तत् कर्मयोग इति नाम। निरोध संहितायाः 12 विधत्वम्। संहिता तु निरोधाख्या तत्र 12धा स्मृता अंगतन्त्रमथाद्यन्तु दोषमन्तन्त्रमतः परम् उपसर्गाभिनं तन्त्र तथाधिष्ठानकं परम् आधारतन्त्रं योगं च बहिस्तत्त्वाधिकारवत् रिक्तयोगाख्यतन्त्रं च पूर्णयोगाख्यमेव च सिद्धयोगाख्यया त्रीणि मुख्यतन्त्रमतः परम् इति 12 भेदास्ते निरोधाय प्रकीर्तिताः। निरोधयोगस्य 12 स्मृतयः सन्ति, 12 संहिताः सन्ति, अध्यायाः सन्ति। अंगतन्त्रम् एकः, दोषतन्त्रं द्वितीयं, तृतीयम् उपसर्गतन्त्रम् उपसर्गः तृतीयम्, अधिष्ठानः चतुर्थः, आधारः पंचमः, बहिः तत्त्वाधिकार बहिः षष्ठः, तत्त्वाधिकारः रिक्तयोगः, पूर्णयोगः, सिद्धियोगः, मोक्षतन्त्र। 12 भेदास्ते निरोधाय प्रकीर्तिताः। कर्मसंहितायां चातुर्विध्यम् ब्रह्मणा गतितास्तत्र चतस्रः कर्मसंहिताः नानाकर्ममयी त्वेका परा त्वेका क्रियामयी बाह्याभ्यन्तररूपेण द्वे अपि द्विविधे स्मृते योगानुशासनं शास्त्रम् इति 16 विस्तरं सुदर्शनमयं विष्णोः उदितं तत्प्रजापतेः। विष्णोः प्रजापतेः यत् 16 प्रकार विस्तरं योगानुशास्त्रं प्रोक्तं तत् द्विविधं नाम निरोध संहिता और कर्म संहिता। कर्म पुनः ब्रह्मणा गदिताः चतस्रः कर्म संहिता सन्ति। येषु नाना कर्ममयी त्वेका परा त्वेका क्रियामयी। एका नाना कर्ममयी तत्र कर्मयोग यत्र यत्किमपि भवति ज्योतिष्ठोम इत्यादीनां वर्णनं भवति। एका क्रियामयी बाह्याभ्यन्तररूपेण द्वे अपि द्विविधे स्मृति। बाह्यक्रियामयी अपरा अभ्यन्तरक्रियामयी उपासनादि शास्त्रपरा। योगानुशासनं शास्त्रम् इति 16 विस्तरम्। योगानुशासनं यत् शास्त्रम् आसीत् पुरा कृतादौ तत् 16 विस्तरं वर्तते। तत् सर्वं सुदर्शनेन भगवतः संकल्परूपेण सुदर्शनेन प्रोक्तम्। पाशुपत स्वरूप वर्णनम्। तंत्रं पाशुपतं नाम पशुपाश प्रमोचनं मद्वक्त्रान्निःसृतं विष्णोः संकल्प प्रविजृंभितम्। इदानीं पाशुपतं शास्त्रं, तंत्रं पाशुपतं नाम पशुपाश विमोचनं, मदवक्तान्निःसृतं विष्णु। मदवक्तात् अहिर्बुध्य भगवतः अहिर्बुध्य रुद्रस्य वक्त्रात् निःसृतम्। और विष्णोः संकल्प प्रविजृंभितं। विष्णोः संकल्पः सुदर्शनं, तेन तस्य उपब्रह्मणं कृतम्। पाशुपतं पाशुपतस्य अष्टकाण्ड। पाशुपतशास्त्रं कीदृशं भवति? अष्टकाण्डमयः पाशुपतशास्त्रम्। अष्टकाण्डमिदं प्रोक्तं मया तन्त्रमनुत्तमं पतिकाण्डमथाद्यन्तु पशुकाण्डमतः परं
पाशकाण्डं तृतीयं तु प्रोक्तं पञ्चप्रभेदतः शुद्धचर्या च मिश्रा च काण्डे द्वे परिकीर्तिते देवकाण्डमथो षष्ठं दीक्षाकाण्डमतः परं सायुज्यमष्टमं प्रोक्तं काण्डं पाशुपतं महदे अष्टकाण्डमिदं शास्त्रं सुदर्शनमयं हरेः दिव्यं पाशुपतं शास्त्रं मयैवोक्तं महामुने। मयैवोक्तं मया अहिर्बुधनेन प्रोक्तम् सुदर्शनमयं यतो हि सुदर्शनस्य सर्वशास्त्रमयत् शस्त्रमयत्वं शास्त्रमयत्वं च पुरा प्रतिपादितम् अतएव मया एव प्रोक्तम् सुदर्शनमयं सुदर्शन अष्टकाण्डे पतिकाण्डं पशुकाण्डं पाशकाण्डम् एवं पञ्चभेदः पञ्चप्रकारः पाशकाण्डम् एकः पतिकाण्डं द्वितीयः पशुकाण्डं कति जाता सप्तकाण्ड शुद्धचर्या मिश्रचर्या इति काण्डद्वयं देवकाण्डं दीक्षाकाण्डं नहीं ये अस्मिन् एव अन्तर्गते पञ्चसङ्ख्या पृथक् नास्ति पतिकाण्डं पशुकाण्डं पाशकाण्डं शुद्धचर्या मिश्रचर्या देवकाण्डं दीक्षाकाण्डं चतुर्थी शुद्धचर्या पंचमी मिश्रचर्या षष्ठः देवकाण्डं षष्ठम देवकाण्डं सप्तमं दीक्षाकाण्डं अष्टम सायुज्यकाण्डं तो एवं पाशुपतम् अष्टकाण्डमयं पाशुपतशास्त्रं तत्सर्वं मया अर्थात अहिर्बुधनेन रुद्रेण प्रोक्तं तत्सर्वं यतो हि सुदर्शनः भगवतः संकल्परूप सुदर्शनः सर्वशस्त्रमयम् अतएव तन्मयं तस्मिन्नेव अन्तर्भूतम् इदानीं पाशुपतं मुक्त्वा पाञ्चरात्र स्वरूपं यत्तत् सौदर्शनं विष्णुः सात्वतं नाम जृम्भितं भेदो दशविधस्तस्य संक्षेपेण प्रकीर्तितः भगवत्संहिता त्वाद्या तथान्या कर्मसंहिता विद्यामयी तृतीया च चतुर्थीकारसंहिता कर्तव्यसंहिता त्वन्या षष्ठी वैशेषिकी क्रिया सप्तमी गतिता तत्र पूज्या संयमसंहिता अष्टम्यधिकृते चिन्ता नवमी मार्गसंहिता सात्वती गीयते शुद्धा दशमी मोक्षसंहिता एतावत् सात्वतं शास्त्रम् आविरासीत् सनातनात् एतानि पञ्चशास्त्राणि मूलभूतानि वै मुने युगे युगे विभज्यन्ते विष्णुसंकल्पोदितैः। ये दश संख्या सौदर्शनम विष्णु सात्वत संहिता पांचरात्राख्या अस्मिन् अस्याः संहितायाः दश प्रकाराः सन्ति भगवत् संहिता कर्म संहिता विद्या संहिता काल संहिता कर्तव्य संहिता वैशेषिकी संहिता संयम संहिता अधिकार संहिता मार्ग संहिता सात्वती संहिता मोक्ष संहिता दशमी मोक्ष संहिता एतावता पाञ्चरात्रागमे पाञ्चरात्रागमस्य दशसंहितात्मकं स्वरूपं प्रतिपादितम् एतानि पञ्चशास्त्राणि मूलभूतानि शास्त्राणि वैदिकं सांख्यं योगः पाशुपतं पाञ्चरात्रं पाशुपतं सांख्यं सांख्य योग वेद वैदिकं पाशुपत पाञ्चरात्र सात्वतशास्त्रमपि अत्र वर्तते शाश्वतं शास्त्रं पाञ्चरात्रे अन्तर्भूतम् एतानि पञ्चशास्त्राणि यद्वा न यत्र तु दशविधः शास्त्रं प्रोक्तमेव एतानि मूलभूतानि वै मुने युगे युगे विभज्यन्ते विष्णुसङ्कल्पचोदिते प्रतियुगे यदा कलौ पाशुपतशास्त्रं और कृत द्वापरादौ द्वापरे इदं शास्त्रं त्रेतायां सांख्यशास्त्रं योगशास्त्रं कृतयुगे वैदिकं शास्त्रं वेदत्रयी तत्तत् कर्म कर्तृसमाख्याता ताताः शास्त्र्यादि संहिता तत्तत् कर्म कर्तृसमाख्याता तासाः शास्त्र ताताः त्रय्यादि संहिता त्रय्यादि पंचसंहिताः तत्तत् युगभेदेन भगवतः विष्णुसंकल्पेन
प्रेर्यन्ते प्रादेशिक्यो निवर्तन्ते ह्रासकालानुकालतः। तस्य प्रवर्तनं निवर्तनं च तत्र कालादि अनुरोधेन भवति इति तावता पाञ्चरात्रस्वरूपं निर्णीतम्। शास्त्राभास प्रवृत्तौ कारणं तो एतावता षट्शास्त्राणां यानि शास्त्राणि यत्र वर्णितानि तानि षट्शास्त्राणि आसन्। अग्रे शास्त्राभासः ते शास्त्रा स्थूलेक्षिकया ते शास्त्रसदृशाः प्रतीयन्ते किन्तु वस्तुतः तेषां सत्ता नास्ति। तेषां शास्त्राणि प्रामाणिकत्वम् आप्तत्वं नास्ति। हिंस्राणां मोहनार्थाय संकल्पाय एव वैष्णवाः शास्त्राभासा प्रवर्तन्ते देव ब्रह्मर्षि वक्त्रतः। अत्र शास्त्राभासानाम् अपि सप्रयोजनत्वं प्रतिपाद्यते। कथं देव ब्रह्मर्षि वक्त्रतः देवतानां ब्रह्मर्षयः बृहस्पतिः शक्रः भूत्वा यद्वा शक्रः बृहस्पतिः शक्रः भूत्वा असुरान् व्यामोहयामास। ब्रह्मर्षि तत्रापि हिंस्राणां राक्षसादीनां मोहनार्थं यत् शास्त्राभासाः प्रणीताः तेषामपि अत्र वर्णनं ते शास्त्राभासा ते तत्र भ्रम इत्यादि विप्रलिप्सा भ्रम इत्यादि दोषाभ्यां तेषाम् आप्तत्वं यद्यपि नास्ति तथापि देवब्रह्मर्षि वक्त्रता निर्गता अतएव तेषां शास्त्र इति संज्ञा भवति शास्त्राभासाः। उक्तार्थनिगमनम् एष प्रमाणयोर्व्यूहो दिव्यः सौदर्शनः परः शब्दार्थप्रविभागेन गदितस्ते महामुने। एतावता प्रमाणव्यूह द्विविधं प्रमाणव्यूहं प्रोक्तम्। सुदर्शनस्य पर्याय शब्दाः तदग्रे सौदर्शनः विष्णुसङ्कल्पः इत्यादि ये सन्ति ते तत्र कश्चित् विभ्रमः मा भूत् इति कृत्वा एभ्यः सुदर्शनपदस्य पर्यायाः उपन्यस्यन्ते। प्राणः माया क्रिया शक्तिः भावः उन्मेषः उद्यमः। प्राणः माया क्रिया शक्तिः भावः उन्मेषः उद्यमः सुदर्शनं संकल्पः शब्दाः ये 10 विधाः पर्यायाः सन्ति। तो एतेषां यत्र क्वापि एतेषां प्रयोगः विद्यते तत्र सुदर्शन एव अभिप्रेतं सुदर्शनम् अभिप्रेतम् इति मत्वा तत्र कश्चित् विभ्रमः न करणीयः। पञ्चानामपि शास्त्राणां भगवती निष्ठा वेदत्रयी सांख्य योग पाशुपत और वैष्णव पांचरात्रा तेषां पञ्चानाम् अपि शास्त्राणां भगवती निष्ठा। तो अत्र पञ्चानाम् इति शास्त्राभासानां ह्रासकालानुकालः। निष्ठा त्वयैकेव भगवती निष्ठा तु एकैव निष्ठा तु एकैव शास्त्राणाम् एतेषां पंचवर्तमानि। तत्र तन्त्रसारे एका युक्तिः आसीत् ये नानाविधानां शास्त्राणां कर्ता ईश्वरः एकः अनेकः वा। वादी कथयति एक एव ईश्वरः यदि अनीश्वर कर्तृत्वात् तेषां प्रामाणिकत्वं न भविष्यति। प्रामाणिकत्वे सति तस्मिन् यद् भेदादिकं लेतु ईश्वरस्य तत् वदतो व्याघातः। यत्र भेदवादपराणां शास्त्राणां कर्ता ईश्वरः एकः तेन अस्माकं प्रयोजनं साधितम्। तन्त्रशास्त्रे अतीव बहु विदग्धा युक्तिः वर्तते। शास्त्रं निष्ठा तु एकैव शास्त्राणाम् एतेषां पंचवर्तमानाम्। वेदांत शास्त्रे एकः मधुसूदन सरस्वती स्वामिनां सिद्धांत बिन्दुः वर्तते। तस्य टीका अस्ति गौडब्रह्मानंद सरस्वती इति नामधेयस्य विदुषा।
विश्वेश्वरं विश्वगुरुं प्रणम्य विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुरुवे किमपि प्रयत्नं। तत्र विश्वेश्वरं विश्वगुरुं प्रणम्य, विश्वगुरु इति पदेन विश्वेषाम् आस्तिक पंचदर्शन्याः आस्तिक षड्दर्शन्याः कर्तृत्वं भगवतः विश्वनाथस्य एव। तद्वत् अत्रापि हिंस्राणां मोहनार्थाय ये वैष्णवाः संकल्पाः शास्त्राभासाः तेषामपि कर्तृत्वम् आपाततः अत्र निष्ठा इति पदं प्रयुक्तं। निष्ठा तु एकैव शास्त्राणाम् एतेषां पंचवर्त्मनां, तो तत् निष्ठा एकैव वर्तते। तो अनेन सूच्यते यत् नानात्वपराणां शास्त्राणाम् अपि एक ईश्वर कर्तृत्वात् वस्तुतः अद्वैत भाव एव प्रयोजनं वर्तते। अत्र श्रीचरणः विष्णुः इति तत्र विश्वगुरु विश्वेश्वर अत्र विष्णु तत्र नामभेद। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य, श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुरुवे किमपि प्रयत्नं। तत्र नास्तिक पंचदर्शन्याः कर्तृत्वम् अपि भगवतः विश्वनाथस्य एव। तत्र लिखति कस्मिंश्चित् प्रबन्धे केनचित् विदुषा लिखितं अन्नमयादि बहु अन्नं कुर्यात् तद्व्रतं ये लिखितं तत्र नमस्ते येन केन विधिना बहु अन्नं कुर्यात् तद्व्रतं तस्य तस्मात् जया गया च विदया बहुवन्नं प्राप्नुयात्। यया गया च विदया बहुवन्नं प्राप्नुयात्। चार्वाक दर्शनस्य अपि यया गया मया अस्मिन् स्थले यया गया च विधया शब्द इति वर्तते। विधिसम्मत एव धनमार्जनं न विधि विरुद्धं न क्रियते इति मया उपजीव्यादि लाभे तु जीवन मुक्ति सुखम कुतः। सदाशिव ब्रह्मेन्द्र किरणावल्यां लिखति उपदेश पंचकस्य भाष्यं वर्तते किरणावली। तत्र उपजीव्यादि अलाभे तु जीवन मुक्ति सुखम कुतः। अतः उपजीव्यादि क्षुत्पिपासादिभिः अर्दिताः शीतोष्णादिभिः भूयैव देहाभिमानं वर्धते। तयैव यतीनां कृते सुखसाध्य भैक्षमशनम् इत्येव विधीयते। न वृथा दुःखसुखाभ्यां शरीरम् उपतापयेत्। शरीरस्य सुखेन अपि देहाभिमानं वर्धते, सुखे दुःखेन अपि वर्धते। अतएव विधिभिः जीवन्मुक्तैः जीवन्मुक्ति सौख्याय येन यया कया विधया बहुवन्नं कुर्यात् तद्व्रतम्। ये व्रतम् एतत् तद्व्रतम्। तस्मात् जया गया च विधया विधया तत्र चार्वाक दर्शनम् अपि सुसम्मतम्। यदि परंपरया मुक्ते अद्वैते समर्पकत्वं। स्वामी तो बहु व्याख्यान चार्वाक दर्शनं वर्तते, किन्तु मया कथितं विधिसम्मत एव कर्तव्यं, न तु विधिहीनं न कर्तव्यं। तत्र मतान्तरे विधिहीनम् अपि स्वीकृतं। मूले उपजीव्यादि अलाभे सर्वं किमपि न सेत्स्यति। अतः विधिपूर्वम् अविधिपूर्वकं भियादेयं अदेयम् इति भिया अदेयं श्रद्धया अदेयम् अश्रद्धया अदेयम् इति एवंविध विग्रहः कुर्वन्ति। किन्तु तत्र केनचित् विदुषा अन्नमयकोशस्य विवेके अस्य समर्पकत्वं वर्तते। अतएव बहुवन्नं कुर्यात् इत्यादीनां चार्वाक दर्शनपरत्वेपि सुसंगतत्वं। यतोहि अग्रे मुख्ये समर्पकत्वं स्यात्। अतएव तो तत्र भवतां मते विधया विधि इत्यनेन विधिपूर्वकं ऋतामृताभ्यां जीवेत नश्ववृत्त्या कथञ्चन ये किं वर्तते भागवते ऋतं कर्षणं प्रोक्तम्। अमृत ऋतं शिलोंशवृत्त्या कर्षणम् उञ्चवृत्त्यापि स्वीकृतं तत्र। यया कया विधया बहुवन्नं कुर्यात्
प्राप्नुयात्। निष्ठा तु एकैव शास्त्राणाम् एतेषां पञ्चवर्त्मनां पञ्चविधानां शास्त्राणां तत्र भङ्ग्या शास्त्राभासानाम् अपि एक एव निष्ठा शास्त्रं सुदर्शनं नाम तदर्थो विष्णुरव्ययः। प्रमाणमथ उद्दिष्टो लेशतोऽयं महामुने। ये उद्दिष्टः लेशतः नाम केवलं संक्षेपेण ये अस्माभिः उद्दिष्टम् अर्थात ये भगवान अहिर्बुद्ध्यः कथयति व्यूह सौदर्शनो विष्णोः किं भूयः श्रोतुमिच्छति इति श्री पांचरात्रे तंत्र रहस्ये अहिर्बुद्ध संहितायां शब्दात्मक प्रमाण व्यूह विशेष रूप निरूपणम नाम द्वादशोऽध्यायः। प्रमाणार्थ निरूपणम त्रयोदशोऽध्यायः श्वः इत्यस्यामः। इदानीं किञ्चित् विलम्बः जातः। ओम सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभस्त्रियं नमामि विष्णुं शिरसा चतुर्भुजं। नारायण।